राधे राधे, जय श्री कृष्ण। कर्म वेदिका एक बार फिर से आप सभी का स्वागत करती है। YouTube पर आपने पितृदोष के नाम पर डराने वाले बहुत से वीडियो देखे होंगे जो बताते हैं कि कैसे पितृदोष जीवन को बर्बाद कर देता है। लेकिन आज मैं आपको ज्योतिष का वो गहरा रहस्य बताने जा रही हूँ जो कोई नहीं बताता, जिसे हम कहते हैं पितृ आशीर्वाद राजयोग। वैदिक ज्योतिष में हमारी कुंडली का नवम भाव, जो हमारे भाग्य का स्थान है, वही हमारे पितरों का भी स्थान होता है। जब तक नवम भाव जागृत नहीं होता, आपकी कुंडली के गज केसरी या बुधादित्य जैसे बड़े बड़े राजयोग भी सोए रहते हैं। अमावस्या का दिन केवल तर्पण का नहीं है, ये नवम भाव के उस अदृश्य ताले को खोलने का दिन है। जब पितृ तृप्त होकर मुस्कुराते हैं तो भाग्य का दरवाजा अचानक खुलने लग जाता है और जीवन में रुके हुए कार्य, धन और सफलता तेजी से आने लगते हैं। आज इस पावन अमावस्या के अवसर पर हम पितृ गायत्री मंत्र का 108 बार दिव्य अनुष्ठान करेंगे। 108 की संख्या ब्रह्मांड के 27 नक्षत्रों और उनके 4 चरणों का पूर्ण स्वरूप है। जब आप इस मंत्र को 108 बार सुनते या जपते हैं तो इसकी ध्वनि तरंगे सीधे पितृलोक तक पहुंचकर आपके पूर्वजों को शांति और आपको उनका अखंड आशीर्वाद प्रदान करती है। अब अपने नेत्र बंद करें, अपने पूर्वजों का स्मरण करें और 108 बार इस अत्यंत शक्तिशाली पितृ गायत्री मंत्र का श्रवण करें। हथ विनियोगः। ओम अस्य श्री पितृ गायत्री मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पितृदेवो देवता आत्मनः सर्वपितृदोष निवारणार्थे नवम भाव जागृते पितृ आशीर्वाद राजयोग प्राप्त्यर्थे च जपे विनियोगः। इस पितृ गायत्री मंत्र के ऋषि ब्रह्मा हैं, छंद गायत्री है, पितृ देवता हैं और इसका जाप सभी पितृदोषों के निवारण, भाग्य भाव को जागृत करने और पितृ आशीर्वाद से राजयोग की प्राप्ति के लिए किया जा रहा है। अथ मंत्र जाप। ओम पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। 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 ओम पितृभ्यः विद्महे महायोगिभ्यः धीमहि
तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगेभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ
पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि
तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ
पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ पितृभ्यः विद्महे महायोगिभ्यः धीमहि तन्नो पितृः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। अर्थात हम अपने पितरों और महायोगियों को जानते हैं और उनका ध्यान करते हैं। वे पितृदेव हमें सन्मार्ग पर चलने की प्रेरणा और आशीर्वाद प्रदान करें। मार्कंडेय पुराण में पितरों की स्तुति का फल बताते हुए कहा गया है, आयु प्रजाम धनम विद्याम स्वर्गम मोक्षम सुखानि च प्रयच्छन्ति तथा राज्यम पितरः श्राद्ध तर्पितः। अर्थात जो व्यक्ति अमावस्या या श्राद्ध के दिन पितरों को प्रसन्न करता है, पितृदेव उसे लंबी आयु, सुयोग्य संतान,
धन, विद्या, सुख, मोक्ष और यहाँ तक कि राज्य, उच्च पद भी प्रदान करते हैं। अमावस्या पर किया गया यह पाठ आपके घर में एक सकारात्मक ऊर्जा का निर्माण करता है और भाग्य भाव को बल देता है। लेकिन क्या आपकी व्यक्तिगत जन्म कुंडली में राहु केतु नवम भाव को पीड़ित कर रहे हैं? क्या आपके प्रारब्ध में कोई ऐसा सोया हुआ राजयोग है जिसे सही समय पर जागृत करने की आवश्यकता है? अपने भाग्य भाव, करियर और जीवन के महत्वपूर्ण मोड़ों को गहराई से समझने के लिए आप अपनी जन्म पत्रिका का विश्लेषण करवा सकते हैं। कर्म वेदिका में हम आपके समय और प्राइवेसी का सम्मान करते हैं, इसलिए सभी परामर्श अत्यंत विस्तार पूर्वक आपको लिखित माध्यम से प्रदान किए जाते हैं। सही समय पर मिला सटीक ज्योतिषीय मार्गदर्शन आपके संघर्ष को सफलता में बदल सकता है। संपर्क सूत्र आपके स्क्रीन पर आपको दिख रहा है। मिलते हैं अगले वीडियो में, तब तक के लिए अपना और अपनों का ख्याल रखिए। राधे राधे, जय श्री कृष्ण।